Shri Gurubhyo Namaha, Shri Matre Namaha. Welcome to Vedajanani. Devi Mahatmyam Ashtamodhyayah Raktabijavadaha Adhyata Devata Bhavani Mahatripura Sundari. Dhyanam Arunam Karunatarangitakshin Dhrutapashankushapushpabanachapam अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। ॐ ऋषिरुवाच। चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः ततः कोपपराधीन चेता शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानाम् आदिदेशः। अद्य सर्वबलैर्दैत्या षडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्भृताः। कोटिवीर्याणि 50 असुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया। कालकादौर्हृदा मौर्या कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम। इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः। आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम्। ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत्। धनुर्ज्यासिंह घण्टानान्नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारिताननाम्। तन्निनादमुपश्रुत्य दैत्यसैन्यैश्चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः। एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषाम् भवायामरसिंहानामतिवीर्यबलान्विताः। ब्रह्मेश गुह विष्णूनां ततेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः। यस्य देवस्य यद्रूपं यथा भूषणवाहनं तत्त्वदेव हि तच्छक्तिरसुरान्योद्धुमाययौ। हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणी साभिधीयते। माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा। कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी। तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशार्ङ्गखड्गहस्ताभ्युपाययौ। यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रतीं तनुम्। नारसिंही नृसिंहस्य बिभ्रती सदृशं वपुः प्राप्ता तत्र सटाक्षेप क्षिप्त नक्षत्र संहतिः। वज्रहस्ता तथैवेन्द्री गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा। ततः परिवृतस्ताभिर्ईशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रं मम प्रीत्याह चण्डिकाम्। ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा। चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी। सा चाह धूम्रजटिलमीशानम् अपराजिता। दूतत्वं गच्छ भगवन् पार्श्वन् शुम्भनिशुम्भयोः। ब्रूहि शुम्भन्निशुम्भं च दानवावति गर्वितौ। ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः। त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः। यूयं प्रयात पातालै यति जीवितुमिच्छत। बलाबले पाददचेत् भवन्तो युद्धकाङ्क्षिणः। तदा गच्छत तृप्यन्तु मच्छिवापिशितेन वा। यतो नियुक्तो दैत्येन तया देव्या शिवः स्वयं। शिवदूतीति लोकेऽस्मिंस्ततः सा ख्यातिमागताम्। तेऽपि श्रुत्वा वचो देव्या शर्वाख्यातं महासुराः। अमर्षा पूरिता जग्मुर्यत्र कात्यायनी स्थिता। ततः प्रथममेवाग्रे शरशक्तृष्टिवृष्टिभिः। ववर्षुरुद्धतामर्षास्तान् देवीममरारयः। सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वधान्। चिच्छेदलीलयाध्मात धनुर्मुक्तैर्महेषुभिः। तस्याग्रतस्तथा काली शूलपातविदारितान्। खट्वाङ्गपोतितांश्चारीं कुर्वतीं व्यचरत्तदा। कमण्डलुजलाक्षेपहतवीर्यान् हतौजसः। ब्रह्माणी चागरोच्छत्रून् येन येन स्म धावति। माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी। दैत्यान् जघान कौमारी तथा शक्त्यातिकोपनाम्। ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः। पेथुर्विदारिताः पृथ्व्यां रुधिरौघप्रवर्षिणः। तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षसः। वाराहमूर्त्या नपतंश्चक्रेण च विदारिताः। नखैर्विदारितांश्चान्यान् भक्षयन्ती महासुरान्। नारसिंही चचाराजौ नादापूर्णदिगम्बराम्। चण्डाट्टहासैरसुरा शिवदूत्यभिधूषिताः। पेथुः पृथिव्यां पतितांस्तांश्चकादात सा तदा। इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान्। दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकाः। पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान्। योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः। रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः। समुत्पतति मेदिन्यान् तत्प्रमाणस्तदासुरः। युयुधे स गदापाणिरिन्द्रशक्त्या महासुरः। ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत्। कुलिशेनाहतस्याशु बहु शुश्रावशोणितम्। समुत्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमाः। यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः। तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः। ते चापि युयुधुस्तत्र पुरुषा रक्तसम्भवाः। समं मातृभिरत्युग्र शस्त्रपातातिभीषणम्। पुनश्च वज्रपातेन क्षतमस्य शिरो यदा। ववाह रक्तं पुरुषास्ततो जाता सहस्रशः। वैष्णवी समरे चैनं चक्रेणाभिजगानः। गदया ताडयामास ऐन्द्रीतमसुरेश्वरम्। वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तन् तत्प्रमाणैर्महासुरैः शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् सा चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्याहतस्य बहुधा शक्ति शूलादिभिर्भुवि पपातयो वै रक्तौघस्तेना सञ्चतशोऽसुराः तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देव भयमाजग्मुरुत्तमम्। तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच काळीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दोन्महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ती चररणे तदुत्पन्नान् महासुरान्। एवमेष क्षयन् दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्र न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तान् ततो देवी शूलेनाभिजघानतम् मुखेन काली जगृहे रक्तबीजस्य शोणितम् ततो सा वा जघानाथ गदया तत्र चण्डिकाम् न चास्या वेदनां चक्रे गदा पातोऽल्पिकामपि तस्याह तस्य देहातु बहु शुस्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येऽस्या रक्तपातान् महासुराः तांश्चकादात चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिरुष्टिभिः जघान रक्तबीजन्तन् चामुण्डा पीतशोणितम् स पपात महीपृष्ठे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशा नृप तेषां मातृगणो जातो ननर्ता शृङ्गमदोद्धतः। ह्रीं ॐ ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये अष्टमोऽध्यायः। I request you to subscribe to Veda Janani and hit a like and share with your family and friends.